දක්షಮರ್ತಿ ್ಟೋತ್ತರ ಸತනාಮವಿ ஓம் विද్්‍යරපి නೇනම මಯෝගಿ නೇනම ಶද್ධඥාන නೇනම පిනාಕದ್ తೇනම రతනාಲංෘత सರವංගి නೇනම రతනಲ නම ජటధරಯනම ගంగాధරಯනම ॐ अचलवासिने नमः ॐ महाज्ञानिने नमः ॐ समाधिकृते नमः ॐ अप्रमेयाय नमः ॐ योगनिधये नमः ॐ तारकाय नमः ॐ भक्तवत्सलाय नमः ॐ ब्रह्मरूपिणे नमः ॐ जगद्व्यापिने नमः ॐ विष्णुमूर्ति नमः ॐ पुरातनाय नमः ॐ उक्षवाहाय नमः ॐ चर्मवाससे नमः ॐ पीताम्बरविभूषणाय नमः ॐ मोक्षदायिने नमः ॐ मोक्षनिधये नमः ॐ अन्धकारये नमः ॐ जगत्पते नमः ॐ विद्याधारिणे नमः ॐ शुक्लतनवे नमः ॐ विद्यादायिने नमः ॐ गणाधिपाय नमः ॐ प्रौढापस्मृतिसंहर्त्रे नमः ॐ शशिमौलये नमः ॐ महास्वनाय नमः ॐ सामप्रियाय नमः ॐ अव्ययाय नमः ॐ साधवे नमः ॐ सर्ववेदैरलङ्कृतायै नमः ॐ हस्तवाह्निधराय नमः ॐ श्रीमते मृगधारिणे नमः ॐ वशङ्कराय नमः ॐ यज्ञनादाय नमः ॐ क्रतुध्वंसिने नमः ॐ यज्ञभोक्त्रे नमः ॐ यमान्तकाय नमः ॐ भक्तानुग्रहमूर्तये नमः ॐ भक्तसेव्याय नमः ॐ वृषध्वजाय नमः ॐ भस्मोद्धूलितसर्वाङ्गाय नमः ॐ अक्षमालाधराय नमः ॐ महते नमः ॐ त्रयीमूर्तये नमः ॐ परब्रह्मणे नमः ॐ नागराजैरलङ्कृतायै नमः ॐ शान्तरूपाय महाज्ञानिने नमः ॐ सर्वलोकविभूषणाय नमः ॐ अर्धनारीश्वराय नमः ॐ देवाय नमः ॐ मुनिसेव्याय नमः ॐ सुरोत्तमाय नमः ॐ व्याख्यानदेवाय नमः ॐ भगवते नमः ॐ रविचन्द्राग्निलोचनाय नमः ॐ जगद्गुरुवे नमः ॐ महादेवाय नमः ॐ महानन्दपरायणाय नमः ॐ जटाधारिणे नमः ॐ महायोगिने नमः ॐ ज्ञानमालैरलङ्कृताय नमः ॐ व्योमगङ्गाजलस्थानाय नमः ॐ विशुद्धाय नमः ॐ यतये नमः ॐ ऊर्जिताय नमः ॐ तत्त्वमूर्तये नमः ॐ महायोगिने नमः ॐ महासारस्वतप्रदाय नमः ॐ व्योममूर्तये नमः ॐ भक्तानामिष्टाय नमः ॐ कामफलप्रदाय नमः ॐ परमूर्तये नमः ॐ चित्स्वरूपिणे नमः ॐ तेजोमूर्तये नमः ॐ अनामयाय नमः ॐ वेदवेदाङ्गतत्त्वज्ञाय नमः ॐ चतुःषष्टिकलानिधये नमः ॐ भवरोगभयध्वंसिने नमः ॐ भक्तानामभयप्रदाय नमः ॐ नीलग्रीवाय नमः ॐ ललाटाक्षाय नमः ॐ गजचर्मणे नमः ॐ गतिप्रदाय नमः ॐ अरागिणे नमः ॐ कामदाय नमः ॐ तपस्विने नमः ॐ विष्णुवल्लभाय नमः ॐ ब्रह्मचारिणे नमः ॐ सन्यासिने नमः ॐ गृहस्थाश्रमकारणाय नमः ॐ दान्ताय नमः ॐ शमवतां श्रेष्ठाय नमः ॐ सत्यरूपाय नमः ॐ दयापराय नमः ॐ योगपट्टाभिरामाय नमः ॐ वीणाधारिणे नमः ॐ विचेतनाय नमः ॐ मतिप्रज्ञासुधाधारिणे नमः ॐ मुद्रापुस्तकधारणाय नमः ॐ वेतालादिपिशाचौघराक्षसौघविनाशनाय नमः ॐ रोगाणां विनिहन्त्रे नमः ॐ सुरेश्वराय नमः इति श्रीदक्षिणामूर्ति अष्टोत्तरशतनामावलिः सम्पूर्णम्